मोजिल्ला फायरफॉक्स सर्च ऑटो कंप्लीट वैशिष्ट्यानि च इत्यस्मिन् स्पोकेन ट्यूटोरियल मध्ये स्वागतम्। पाठेऽस्मिन् पठामः एड्रेस बारस्थं सर्च उपयोगं, सर्च इंजिन्स व्यवस्थापनं, फाइंड बार उपयोगं, ऑटो कंप्लीट उपयोगं च। एतत् पाठार्थं वयं उबुन्तु 10.04 मध्ये फायरफॉक्स संस्करणं 7.0 उपयुञ्ज्महे। सामान्यतः जनाः अन्तर्जाले सूच्यांशशोधनम् आधिक्येन कुर्वन्ति। तत्र विशिष्टजालपुटस्य अन्यसूच्यांशस्य वा शोधनं शक्यम्। मोजिल्ला फायरफॉक्स मध्ये कतिपय कार्यक्षमताः सन्ति याः अन्तर्जाले सूच्यांशशोधनं सुकरं कुर्वन्ति। तासु कतिचन पश्यामः। तत्र एकः मार्गः नाम अन्यजालपुटानां सम्पर्कः। तथा च सर्च इंजिन्स जालपुटानि अपि भवन्ति। URL मध्ये टङ्कयतु www.google.com। गूगल मुखपृष्ठम् उद्भवति। गूगल मुखपृष्ठस्य लेखनपिटके टङ्कयतु इमेल, सर्च नुदतु। सर्च इंजिन सर्वाणि उत्तराणि दर्शयति। वयं पश्यामः यत् उपरितन उत्तरं जीमेल निमित्तम् अस्ति, ईमेल फ्रॉम गूगल। किन्तु समानम् इदं कर्तुम् इतोपि सरलतरमार्गः मोजिल्ला फायरफॉक्स मध्ये अस्ति। नेविगेशन टूलबार उपरि URL बारस्य पार्श्वे सर्च बार क्षेत्रम् अस्ति, अथवा साक्षात् सर्च बार क्षेत्रं गन्तुं भवान् Ctrl+K नुदितुं शक्नोति। सर्च बार नुदतु, टङ्कयतु च इमेल। मैग्निफाइंग ग्लास चित्रकं नुदतु यत् तस्य पार्श्वे अस्ति। वयं कंटेंट्स एरिया मध्ये सर्च इत्यस्य परिणामं पश्यामः। वयं पश्यामः यत् प्रप्रथमम् उत्तरं जीमेल निमित्तम् अस्ति, ईमेल फ्रॉम गूगल इति। सर्च बार इत्यस्य वामतः सर्च इंजिन इत्यस्य प्रतीकं भवति यत् परिणामं दर्शयितुम् उपयुज्यते। मोजिल्ला फायरफॉक्स मध्ये गूगल इति औत्सर्गिकं सर्च इंजिन भवति, किन्तु अनेन वयं बाधिताः न भवेम। वयम् अस्माकम् इच्छानुसारं सर्च इंजिन चेतुं शक्नुमः। सर्च बारस्थं गूगल इत्यस्य सर्च इंजिन प्रतीकं नुदतु। वयं पश्यामः यत् याहू, बिंग च इति एताभ्यां सह प्रसिद्धानां सर्च इंजिन्स इत्येषां प्रतीकानां ड्रॉप डाउन बॉक्स आविर्भवति। ड्रॉप डाउन बॉक्स तः याहू चिनोतु। वयं पश्यामः यत् सर्च बार इत्यस्य वामस्थं प्रतीकम् इदानीं याहू प्रतीकत्वेन परिवर्तितम्। अधुना पुनः सर्च बार मध्ये टङ्कयतु इमेल, मैग्निफाइंग ग्लास नुदतु च। अस्मिन् समये वयं पश्यामः कंटेंट्स एरिया मध्ये विद्यमानाः परिणामाः याहू सर्च इंजिन तः आगताः। लक्षयतु यत् परिणामाः किञ्चित् भिन्नाः सन्ति पूर्वतनस्य अपेक्षया। उपरितन परिणामः अधुना जीमेल नास्ति, तत् स्थाने याहू मेल इति दृश्यते। पुनः सर्च इंजिन प्रतीकं नुदतु यत् सर्च बार मध्ये अस्ति। ड्रॉप डाउन बॉक्स मध्ये मैनेज सर्च इंजिन्स चिनोतु। अनेन मैनेज सर्च इंजिन लिस्ट नाम्नः संवादपिटकः उद्घटति। आवल्याम् अन्तिमं पदं चिनोतु। दक्षिणस्थाः पिञ्जाः इदानीं सक्रियाः। रिमूव पिञ्जं नुदतु। वयं पश्यामः यत् अस्माभिः चितं पदम् आवल्यां नास्ति। ओके नुदित्वा संवादपिटकं पिदधातु। पुनः सर्च इंजिन प्रतीकं नुदतु यत् सर्च बार मध्ये अस्ति। मैनेज सर्च इंजिन्स नुदतु। मैनेज सर्च इंजिन लिस्ट संवादपिटकः उद्भवति। संवादपिटकस्य अधः एकं सन्धानम् अस्ति, तत् वदति गेट मोर सर्च इंजिन्स इति। तत् नुदतु। गवेषकस्य नूतनं टैब उद्घटति। एतत् बहूनि सर्च इंजिन्स दर्शयति यानि वयं सर्च बार मध्ये समावेष्टुं शक्नुमः। भवान् स्व आवश्यकतानुसारं यत्किमपि सर्च इंजिन समावेष्टुं शक्नोति। एतत् टैब पिदधामः। तन्निमित्तं नुदामः X यत् टैब इत्यस्य कोणे अस्ति। वयं कंटेंट्स एरिया मध्ये विद्यमानं विशिष्टं टेक्स्ट फाइंड बार इत्यस्य साहाय्येन अन्वेष्टुं शक्नुमः। URL बार मध्ये टङ्कयतु www.gmail.com। एंटर नुदतु। जीमेल मुखपृष्ठे आरोपिते सति एडिट ततः च फाइंड नुदतु। गवेषकगवाक्षस्य अधः फाइंड बार आविर्भवति। फाइंड बार इत्यस्य लेखनपिटके टङ्कयतु जीमेल। टङ्किते सति वयं पश्यामः इदं प्रथमम् उदाहरणं कंटेंट्स एरिया मध्ये प्रकाश्यमानम् अस्ति। नेक्स्ट इति नोदनेन शब्दस्य अग्रिम उदाहरणं प्रकाशितं भवेत्। प्रीवियस नोदनेन शब्दस्य पूर्वतन उदाहरणं प्रकाशितं भवेत्। हाइलाइट ऑल पर्यायं नुदतु। वयं पश्यामः यत् कंटेंट्स एरिया मध्ये सर्वाणि उदाहरणानि प्रकाशितानि भवन्ति।
मोजिल्ला फायरफॉक्स ऑटो कम्प्लीट फंक्शन द्वारा URL बार मध्ये जालसङ्केतानां टङ्कनं सुकरं करोति। सङ्केतस्थले सम्पूर्णस्य जालसङ्केतस्य टङ्कनं नावश्यकं। यथा सङ्केतस्थले टङ्कयतु GMA। वयं पश्यामः यत् मोजिल्ला फायरफॉक्स अस्माभिः टङ्क्यमानं शब्दं स्वयमेव पूर्णीकर्तुं प्रयतते। अनेन जालपुटानां ड्रॉप डाउन आवली आविर्भवति या GMA इति अनेन आरभते। ड्रॉप डाउन आवलीतः जीमेल सन्धानं चिनोतु। कंटेंट्स एरिया मध्ये जीमेल जालपर्णम् आरोप्यते। अस्मभ्यम् इदं न अरोचत चेत् वयमिदं पिधातुं शक्नुमः। एडिट ततः च प्रेफरेन्सेस् नुदतु। विंडोज उपयोक्तारः टूल्स् ततः च ऑप्शन्स् नुदेयुः। प्राइवेसी टैब चिनोतु यत् मेन मेनु टैब आवल्याम् अस्ति। संवादपिटकस्य साक्षात् अधोभागे व्हेन यूजिंग लोकेशन बार सजेस्ट नाम्नः पर्यायः अस्ति। ड्रॉप डाउन आवल्याः बाणं नुदतु। आवलीतः नथिंग चिनोतु। क्लोज नुदित्वा संवादपिटकं पिदधातु। पुनः सङ्केतस्थलं प्रति गच्छामः। टङ्कयामः च GMA। लक्षयतु कापि सूचना न आगच्छति। अस्माभिः पठितं संक्षेपेण सर्चिंग ऑटो कम्प्लीट फीचर्स च। पाठेऽस्मिन् वयम् अपठाम एड्रेस बारस्थं सर्च उपयोगं, सर्च इंजिन्स व्यवस्थापनं, फाइंड बार उपयोगं, ऑटो कम्प्लीट उपयोगं च। व्यापक परीक्षा। सर्च बार मध्ये याहू इति सर्च इंजिन करोतु। स्पोकन ट्यूटोरियल अन्वेषयतु। प्रथम परिणामं नुदतु। पर्णे कतिवारं वीडियो इति शब्दः दृश्यते इति पश्यतु। जालपर्णे वीडियो इति शब्दस्य सर्वाणि उदाहरणानि प्रकाशयितुं हाइलाइट ऑल नुदतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकन ट्यूटोरियल गणः स्पोकन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org संपर्कं करोतु। स्पोकन ट्यूटोरियल इति टॉक टू अ टीचर प्रकल्पभागः असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं घाग नन्दिनी IIT मुम्बईतः आपृच्छते भवतः दर्शनार्थं सम्पर्कार्थं च धन्यवादाः।